रामकृष्ण हरि मी दीपक देशमुख अपने समोर सादर करो श्री श्रीगणेशा नम अ श्रीरामरक्षास्त्र मंत्र बुधकौशिक ऋषि श्रीसीतारामचन्द्रो देवता अनुष्ठुप्छन्दः सीताशक्तिः श्रीमद् हनुमानकीलकम् श्रीसीतारामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुं द्रतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्परदिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल् लोचनं नीरदाभम् नानालङ्कारदीप्तं दधतमुरुजटा मण्डनं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पूषां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनम् जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूनधनुर्बाणपाणिं नक्तं चरान्तकम् स्वलिलया जगत्रातुम् माविर्भूतमजं विभुम् रामरक्षा पठेत्प्राज्ञः पापग्नि सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो द्रतो पातु घ्राणं पातु मखत्राता मुखं सौमि सल जुम्वा विद्या पा कंठम भरत वह स्कंधो दिव्यायुध पा भुजो भग्नेश कामुक सीतापति पाद जा जामदग्नजित मध्यम पातु, जाम पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कठिपातु शक्तिनि हनुमत्प्रभु उरूरघुत्तमपातु रक्षकुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पादो पातु रामोऽखिलं वपू एतां रामबलोपेतां रक्षाम्य सुकृतिपठेत् सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणच्छद्मचारिणः न दुष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिम्प्यते पापे भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यकण्ठे धारयेत्यस्य करस्था सर्वसिद्धयः वज्रपञ्जरणामेदं यो रामकवचं स्मरेत् अवाहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामसकलापदाम् अभिरामस्त्रीलोकानाम् राम सनप्रभु। तरुणोरूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चीनकृष्णा जिनाम्बरो फलमूलशिनो दान्तो तापसौ ब्रह्मचारिणो पुत्रो दशरथस्तेतो भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानाम् श्रेष्ठो सर्वधनुष्मताम् रक्षकुलनिहन्तारो त्राये तान् नो रघुत्तमो आत्तसज्जधनुषावृषुस्पृशावृषया शृशृगणिषङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणा वग्रतपथि सदैव गच्छतां कवची खड्गी चापबानो धरो युवः गच्छन्मनोरथोऽस्माकं रामपातु सलक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकुत्सपुरुषपूर्णकौसल्ययो रघुत्तमः वेदान्तवेद् यज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपे नित्यम् मद्भक्तश्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिर्वैर्न ते संसारिणो नरः रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधि विप्रियं धार्मिकम् राजेन्द्रसत्यसन्धन् दशरथनयनं श्यामलं शान्तमूर्तिम् वन्दे लोकभिरामं रघुकुलतिलकं राघवं रावनारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम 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 श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृणामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजः पुरुतो मारुतिर्यस्य वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरन्तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् आपदामप्रहर्तारम् दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामा नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलया सदा भवतु मे भो राम मामुद्धर राम रामे ते, रामे ते रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम वरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु श्री राम, श्री